शिवकवचम्। अस्य श्रीशिवकवचस्तोत्रमन्त्रस्य वृषभयोगीश्वरऋषिः, अनुष्टुप् छन्दः, श्रीसदाशिवो देवता। ॐ बीजं नमः शक्तिः शिवयेति कीलकं मम साम्ब सदाशिवप्रीत्यर्थे जपे विनियोगः। अथ कवचं। वृषभ उवाच। नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियो जितप्राणः चिन्तेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत् परानन्दमयं महेशं। ध्यानावधूताखिलकर्मबन्धः चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नाम दिव्यं परमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थम्। सर्वत्र मां रक्षतु विश्वमूर्तिः ज्योतिर्मयानन्दघनश्चिदात्मा अणोरणीयानुरूशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोऽष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दत्त्वा सर्वाणि यो नृत्यति भूरिलीला स कालरुद्रोऽवतु मां दवाग्नेः वात्यादिभीतेरखिलाच्च तापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितो रक्षतु मामजस्रम्। कुठारकेटाङ्कुशशूलढक्का कपालपाशाक्षगुणान्दधार चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां। कुन्देन्दुशङ्कस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्त्र ऊरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्छाम्। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्छां दिशि वामदेवः। वेदाभयेष्टाङ्कुशटङ्कपाश कपालढक्काक्षरशूलपाणिः शिदद्युतिः पञ्चमुखो वतात्मां ईशान ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यान्मम चन्द्रमौलिः भालं ममाव्यादत बालनेत्रः नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमायात्सततं कपाली वक्त्रं रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरिशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुः वक्षःस्थलं दक्षमुखान्तको व्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी हेरम्बतातो मम पातु नाभिं पायात्कटिं दुर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात्सुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेव तु वामदेवः। त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु। दिनान्त्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं मां। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायात् व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मां निषण्णं वामव्ययः पातु शिवः शयानम्। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान् मृगव्याध उदारशक्तिः। कल्पान्तकालोग्रपटुप्रकोप स्फुटाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णव दुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यश्वमातङ्गरथा वरूथिनी सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां चिन्त्यान् मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिः चलत्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहर्क्ष मृगादिहिंस्रान् सत्रासयद्विषधनुः पिनाकः। दुःस्वप्न दुःशकुन दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुस्सह दुर्यशांसि। उत्पातताप विषभीतिम सद्ग्रहार्तिं व्याधिंश्च नाशयतु मे जगतामधीशः।